देवकी परमानंदौ कृष्णौ वंदे जगद्गुरो राधारुक्मिणी देव समेत श्रीकृष्ण परमात्मा देवता आवाहयामि स्थापयामि पूजयामि भीष्मपितामहमावाहयामि स्थापयामि पूजयामि पार्थसारथिमावाहयामि स्थापयामि पूजयामि संजयमावाहयामि स्थापयामि पूजयामि धृतराष्ट्रमावाहयामि स्थापयामि पूजयामि वीरब्रह्मेन्द्रदेवतमावाहयामि स्थापयामि पूजयामि गोविन्दाम्बिकामावाहयामि स्थापयामि पूजयामि जगज्जननीश्वरी महादेवतमावाहयामि स्थापयामि पूजयामि श्रीरामचन्द्रस्वामिमावाहयामि स्थापयामि पूजयामि आञ्जनेयस्वामिमावाहयामि स्थापयामि पूजयामि ग्रामदेवतमावाहयामि स्थापयामि पूजयामि ओमकण्डाय नमः गुरुभव पूजयामि ओम अच्युताय नमः जङ्घे पूजयामि ओम अव्ययाय नमः जारणं पूजयामि ओम मलाय नमः ऊरुं पूजयामि ओम अजाय नमः जगलौ पूजयामि ओम अपरोक्षाय नमः कटं पूजयामि ओम चत्वारि शृङ्गात्रयो शिवादाभ्ये शीर्षे दत्तास्तासोच्य तदावन्तोरसपोरोणवेदि महादेवो मध्याह्नम् आविवेश सप्तचशृङ्गाचत्तचित्तोदशीर्षकः न च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः धर्माभिभवात् कृष्ण प्रतिष्ठन्ति कुलस्त्रियः स्त्रीषु दुष्टाः सुवर्षेय जायते वर्णशङ्करः ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः इद श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः जय बोलो श्री कृष्ण परमात्मा को जय बोलो श्री कृष्ण परमात्मा को ओम श्री कृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता द्वितीयोऽध्यायः साङ्ख्ययोगः पूर्णपुरेक्षणो विषेदन्तमिदं वाक्यं ववाच मधुसूदनः ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः श्रीभगवानुवाच कुतस्त्वाकिस्मिन्निदं विषमे समुपस्थितम् अनादिदुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः दैत्यं मात्रगमः द्रोणं च मधुसूदन विशुभिः प्रतिरोत्सामि पूजार्हवरिसूदन ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः गुरो न हत्राहि महानुभावान् श्रेयो भोक्तुं वैक्षमपीह लोके तत्त्वार्थकामांस्तु गुरूनेहैव भुञ्जेय भोगान् रुधिरप्रदिग्धान् ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः प्रपश्यामि ममापनुज्याजुच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य
भूमा वसपत्नवृद्धं राज्यं लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचरेणाधिगच्छति। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। श्रद्धदानश्च संशयात्मा विनश्यति आयामृतोऽस्तिनो परो न सुखं संशयात्मनः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। ज्ञानसंन्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। संशयं योगम् आत्तिष्ठोत्तिष्ठ भारत। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्दशाध्यायः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। जय बोलो श्री कृष्ण परमात्मा को। जय बोलो श्री कृष्ण परमात्मा को। पंचमोऽध्यायः प्रारम्भः। श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संसति यस्य यति तत्परम्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। सन्निष्ठात्परायणाः अत्यन्त्य पुनरावृत्तिः ज्ञाननिर्धूतकल्मषः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। विद्याविनयसम्पन्ने ब्राह्मणे गमहस्तिने सुनिश्चैव शपाके च पंडितः स्वनदर्शनः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। सोपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। जय बोलो श्रीकृष्ण परमात्मा को। ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाशतः कर्मफलं कार्यं कर्म करोति यः सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। यं सन्न्यासमिति प्राहुरोगं तं विद्धि पाण्डव महत्य संन्यास संकल्पो योगी भवति कश्चन। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। तत्तं बुद्धि संयोगं लभते पूर्वदैहिकं यतते चिततो भूयः संसिद्धौ कुरु नन्दन। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। पूर्वाभ्यासेन तेनैव हीतो ह्यवपोचि सः जिज्ञासुरपि योगस्य श्रद्ध ब्रह्माति वर्तते। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। प्रत्यक्षतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परं गतिम्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। तपस्सिद्धोऽधिको योगी जानिभ्योऽपि मतोऽधिकः अन्निविच्छादिको योगी तस्मात् योगी भवार्जुन। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। योगनामाष्टाध्यायः समाप्तः। ओम पूर्णाहुति करिष्ये। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। इति श्रीमद्भगवद्गीता सप्तमोऽध्यायः प्रारम्भः। ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थयोगं युञ्जन्मदास्ययः असंशयं समग्रं मां
यदा ज्ञास्यति तच्छृणु। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః ज्ञानं देहं सविज्ञानमिदं वक्ष्याम्यशेषतः ज्ञात्वा नेह भूयोऽन्यत्तु ज्ञातव्यमवशिष्यते। వాసుదేవాయ స్వాహ వాసుదేవాయ నమః ఇదే శ్రీమద్భగవద్గీత అష్టమాధ్యాయः ప్రారంభः ॐ श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुनोवाच किं तब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః अधिगुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्वा बुद्धबुद्धिमान् स्यात्तुं कृतकृत्नस्य भारत। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః శ్రీమద్భగవద్గీతాసోపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే పురుషోత్తమ ప్రాప్తి యోగో నామ పంచదశోऽధ్యాయः. ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః జై బోలో శ్రీకృష్ణ పరమాత్మకు షోడశోऽధ్యాయः ప్రారంభः ॐ श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता षोडशोऽध्यायः दैवासुर सम्पद्विभागयोगः। भगवानुवाच अभयं सत्त्वसंशुद्धिः ध्यानयोगनवस्थितिः आनन्दमश्चेत्यच्च स्वाध्यायस्तपाद्यम्। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః अहिंसा सत्यमक्रोधश्चागश्चान्तिरपैसुनो दयाभूतेश्वरूप्यम् माधवं हेन च परम्। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః दैवी सम्पद्विमोक्षाय निबन्धाय श्रीमता मासुषः सम्पदं दैवीम् अभिजोतस्य पाण्डव। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః सर्गौ लोकेऽस्मिन् दैवासुरेव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః वृत्ते च निवृत्ते च जनान विगयासुराः न शौचं नाधिसाचारो न सत्यं च यद्विद्यते। ఓం నమో जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम श्रौचम् अद्भुतं रामहर्षणम्। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః व्यासप्रसादश्रुतवानेत गुह्यतमं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयन्तः स्वयम्। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః राजन् संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयो पुण्यः पुरुष्याणि च मुहुर्मुहुः। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః योगेश्वर कृष्णो यत्र पार्थोऽधिरुत्तरः तत्र श्रीर्विजयो भूतिर्भवा नीतिर्मतिर्मम। ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః వాద్య గట్టిమనచి ఇది శ్రీమద్మహాభారతే శతసహస్రికాయాం సంహితాయాం